नमस्ते। वयं सर्वे श्रुतवन्तः स्यां कालिदासः कवीनां राजा इति। अद्य अहं तस्याः उक्तेः आधारं वदामि। कालिदासः भोजमहाराजस्य विद्वत्सभायाम् एकः सभ्यः। कदाचित् कालिदासभोजमहाराजयोः एका घटना जाता। तस्याः घटनायाः कथाम् अद्य वर्णयामि। कृपया शृण्वन्तु। धन्यवादः। कालिदासस्य काले एकः राजा आसीत्, भोजमहाराजः इति। कालिदासभोजमहाराजौ द्वौ स्नेहितौ। एकदा भोजमहाराजः कालिदासस्य सम्माननं कर्तुम् इष्टवान्। सः कालिदासं सम्मानयितुं तस्य विद्वत्सभां प्रति प्रस्थितः। सः कालिदासस्य अभावः अवलोकितवान्। तस्मिन् दिने कालिदासः विरामं स्वीकृतवान्। अतः सः सभायाम् अदृश्यः। कालिदासस्य अनुपस्थितिं प्रतिज्ञाय भोजमहाराजः उक्तवान्, हे विद्वांसः, अहं कालिदासकवेः कविचक्रवर्तिः इति नामधेयं दातुम् इच्छामि इति। एतदुक्त्वा भोजमहाराजः सभायाः आरम्भं कारितवान्। सभामेलनानन्तरं समागताः सर्वे पण्डिताः कवयः च परस्परम् उक्तवन्तः, वयं सर्वे अपि कालिदाससदृशाः विद्वांसः, किन्तु तस्मै किमर्थं पुरस्कारः इति। किन्तु भोजमहाराजस्य गुप्तचाराः एतानि वचनानि श्रुत्वा महाराजं प्रति पण्डितानाम् आक्षेपान् उक्तवन्तः। पण्डितानां वचनानि अधिगत्य महाराजः एकम् उपायं चिन्तितवान्। अग्रिमदिने सः सभायाम् उक्तवान्, अहं श्लोकस्य अन्तिमं पादं वदामि। यः अन्यानि 3 पदानि उत्तमरीत्या कल्पयति सः एव कविचक्रवर्तिः। श्लोकस्य अन्तिमं पादम् एवं गच्छति, टं टं टटं टं टटटं टटं टः इति। एतदुक्त्वा भोजमहाराजः सभां समापितवान्। कवयः सर्वे बहुकालं चिन्तितवन्तः, किन्तु पद्यस्य अन्यानि 3 पदानि सम्यक्तया कल्पयितुं न शक्ताः। अग्रिमदिने दुःखिताः ते सभाम् आगतवन्तः। कालिदासः अपि विरामानन्तरम् आगतः। सः कवीनां खिन्नानि वदनानि दृष्ट्वा सः दुःखस्य कारणं पृष्टवान्। तदा ते कवयः सर्वम् उक्तवन्तः। सद्यः कालिदासः भोजमहाराजं दृष्ट्वा पद्यं पूरितवान्। सर्वे आश्चर्यचकिताः। कालिदासेन उक्तं पद्यमस्ति, राजाभिषेके मदविह्वलाय हस्ताच्युतो हेमघटो युवत्याः सोपानमार्गेषु करोति शब्दं टं टं टटं टं टटटं टटं टः इति पद्यम्। पद्यस्य अर्थम् इदानीं पश्यामः। एकः राजकुमारः, राजकुमारी च स्तः। तयोः विवाहः निश्चितः। राजकुमारस्य पट्टाभिषेकः अपि निश्चितः। पट्टाभिषेकविषये श्रुत्वा राजकुमारी अतीव सन्तुष्टा। अतः सा सन्तोषेण पाकशालां गत्वा अधिकं फलरसं पीतवती। तस्मात् तस्याः किञ्चित् उन्मादनं जातम्। अनन्तरं सा चिन्तितवती, अहं नदीतीरं गत्वा पुण्यजलमानयामि इति। एतत् कर्तुं सा राजकुमारी एकं सुवर्णघटम् आनीय नदीतीरं प्रति प्रस्थितवती। नदीं प्राप्तुं सोपानेषु गन्तव्यमासीत्। सा यदा तेषु सोपानेषु गतवती तदा उन्मादनात् सा हेमघटं पातितवती। तदा हेमघटेन टं टं टटं टं टटटं टटं टः
इति शब्दः कृतः। एतत् पद्यं श्रुत्वा सर्वे कवयः अङ्गीकृतवन्तः कालिदासः कविचक्रवर्ती इति। भोजमहाराजः सुखेन कालिदासस्य सम्माननं कृतवान् इति कथा। अग्रिमसप्ताहे अहं किरातार्जुनीयस्य द्वितीयपद्यस्य विग्रहं करोमि। तत् अनन्तरम् अन्यसंस्कृतविषये चलच्चित्राणि श्रोतुं कृपया सब्स्क्रैब् कुर्वन्तु। धन्यवादः।